तृतीये पुनः अधिकारी भेदेन निष्ठाद्वयं प्रोक्तम्। कर्मारंभ एवतो नैष्कर्म्य निष्ठोपाय इति च अभिहितः। शास्त्रस्य प्रवृत्ति निवृत्ति विषयभूतं बुद्धिद्वयं भगवता वेदात्मना उपदिष्टं द्वितीये अध्याये। सांख्यबुद्ध्याश्रितानां संन्यासं कर्तव्यत्वेन उक्तम्। अर्जुनाय पुनः कर्मण्येवाधिकाराः इति कर्मयोगः उक्तः। कर्मयोगः कर्मयोगम् उक्त्वा तथैव श्रेयःप्राप्तिं नोक्तवान्। एवं श्रुत्वा अर्जुनः पर्याकुलीतभूतबुद्धिः सन् तदनुरूपं प्रश्नः पप्रच्छ भगवन्तं प्रति। जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशवा इति। तस्य समाधिः एवं वर्तते। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघा ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनामिति। तत्र ज्ञानकर्मणोः समुच्चयः नास्त्येव। एकेषां सांख्यबुद्धिः अन्येषां योगबुद्धिः उपदिष्टा इति। न केवलं तथा न, ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः यथा दर्शतले प्रख्ये पश्यत्यात्मानमात्मने इत्यादि स्मरणात् सांख्यबुद्धिः एकेषां योग कर्मयोगबुद्धिरपि अन्येषामिति ज्ञायते। तत्र अग्निहोत्रादि नित्यकर्मणां इह जन्मनि जन्मांतरे सत्त्वशुद्धिकारणानां सत्त्वशुद्धिकारणत्वेन ज्ञानोत्पत्तिद्वारेण ज्ञाननिष्ठहेतूनां कर्मणाम् अनारम्भात् निष्क्रियात्मभावं प्राप्तुं न शक्यते। केवलात् संन्यासात् नैव सिद्धिं भवति। सर्वोऽपि लोकः अवशसन् कर्मकुरुत एव। तस्मात् अज्ञानिना नैव कर्म त्यक्तव्यम्। पुनः कथं कर्म करणीयम् इत्यपि उक्तम्। कथम् इत्युक्ते शास्त्रोपदिष्टं नित्यं कर्म यज्ञार्थं करणीयम्। यज्ञार्थम् इत्युक्ते ईश्वरार्थं। कथं ज्ञायते ईश्वरार्थम् इत्युक्ते तत्र यज्ञो वै विष्णुः इति श्रुतेः। यज्ञः इत्युक्ते विष्णुः ईश्वरः इत्यर्थः। ईश्वराय अनुष्ठितं कर्म बन्धाय नैव कल्पते। अन्यत्र ईश्वरार्पणबुद्ध्या नैव कृतं चेत् तत्कर्म बन्धनाय कल्पत एव। तत्र ईश्वरार्पणं कर्म कर्तव्यम् इति उक्त्वा सयज्ञाः प्रजा सृष्ट्वा इत्यादि श्लोकैः देवताभिः मनुष्याणां सम्बन्धोऽपि उक्तः। अनन्तरं ज्ञानी कृतार्थः, तस्य कर्तव्यत्वं नास्ति। तेन ज्ञानिना अनुष्ठीयमानं कर्म लोकसङ्ग्रहार्थमेव। मनुष्याः सर्वप्रकारैः सत्पुरुषाणां मार्गम् अनुवर्तन्त एव। तस्मात् लोकसङ्ग्रहार्थमेव कर्म कुर्वन्ति ज्ञानिनः इति उक्त्वा पश्चात् अधर्ममूलः कामः इति उक्त्वा तस्य निग्रहमपि उक्तवान्। तत्र कर्म कर्तुं किं कारणमिति पृष्टे काम एव कर्म कर्तुं कारणं। यस्य कामो भवति सः तत् कामनिवारणाय किमपि चेष्टां कर्म करोति। तत् कर्मस्य फलं चेष्टायाः फलं स्वीकर्तुं देहम् उपादत्ते। तदर्थं सर्वस्य अनर्थस्य कारणं काम एव इति दर्शयित्वा तस्य कामः निग्रहं कथं भवति इति निग्रहमपि भगवता उक्तम्।